सुमतिरुजूयताम् देवानाग्मुरतिरभिरो निवर्तताम् देवानाग्मुसख्यामुपसतिमाव्ययं देवाना आयुः प्रतिरन्तु जीवसे तां पूर्वयानि विदाहुमहे वयमितरमदितिमध्यमाश्रितम् आर्यमानो यथा वेदसामवृद्धि रक्षितपायुरदध्वस्वस्तैः स्वस्ति न इन्द्र वृद्धस्तु हरी बोल, हरी बोल, हरी हरी बोल, हरी। भद्रं कर्णे विशृणुयाम देव भद्रं पश्येम स्थिरैरङ्गैः सुष्ठुवाग्स्वस्तनोर्भिः व्यसीमहि देवहितं सदायुः तदमिन्नो शरदो अन्ति देवाजतरा स्वस्तनोर्भिः व्यसीमहि देवहितं सदायुः तदमिन्नो शरदो अन्ति देवाजतरान् सकराजरसन्तनो नाम पुत्रासो यतरा पितरो भवन्ति मानो मध्यारीखतर्जुगन्तो अदिति घोर अदिति अन्तरिक्यमजरति माता स पिता स पुत्रः विश्वे देवा अजर्तिर्पञ्च जना अजर्ति जातमजर्ति जानित्वं मां यो शान्तिरन्तरिक्ष्यग् शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे शान्तिर्ब्रह्म शान्तिः सर्वज्ञ शान्तिः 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 साम शान्तिरेधि।